श्रीनारायणीयम् विंशदशकम् ऋषभयोगीश्वरचरितम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेद्रराजाधुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टि मध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञा स्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाण तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियाया मतमेरुदेव्यां त्वमंशतो भूरुषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोके भृतिराज्यभारम् निधायनाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अतो त्वहन्नात्मरथाशयोऽपि अजीजनत्तत्र शतं तनूजान् येषां क्षितिषो भरतोऽग्रजन्मा न वा भवन्योगी वरा न वाण्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्रा तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योत मुनीन्द्रमध्ये विरिक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपेशा च चर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपं दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरो वातनाथ इति ऋषभयोगीश्वरचरितवर्णनम् विंशतितमदशकं समाप्तम्।